श्रीशिवप्रातस्मरणस्तोत्रम्। प्रातः स्मरामि भवभीतिहरं सुरेशम् गङ्गाधरं वृषभवाहन अम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशम् संसाररोगहरमौषधं द्वितीयम्। प्रातर्नमामि गिरीशं गिरिजार्धदेहम् सर्गस्थितिप्रलयकारणमादिदेवम् विश्वेश्वरं विजितविश्वमनोभिरामम् संसाररोगहरमौषधं द्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यम् वेदान्तवेदमदनद्यं पुरुषं महान्तम् नमामि भेदरहितं षड्भावशून्यम् संसाररोगहरमौषधं द्वितीयम्। प्रातः स्मरामि भवभीतिहरं सुरेशम् गङ्गाधरं वृषभवाहन अम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशम् संसाररोगहरमौषधं द्वितीयम्। प्रातर्नमामि गिरीशं गिरिजार्धदेहम् सर्गस्थितिप्रलयकारणमादिदेवम् विश्वेश्वरं विजितविश्वमनोभिरामम् संसाररोगहरमौषधं द्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यम् वेदान्तवेदमदनद्यं पुरुषं महान्तम् नमामि भेदरहितं षड्भावशून्यम् संसाररोगहरमौषधं द्वितीयम्। प्रातः स्मरामि भवभीतिहरं सुरेशम् गङ्गाधरं वृषभवाहन अम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशम् संसाररोगहरमौषधं द्वितीयम्। प्रातर्नमामि गिरीशं गिरिजार्धदेहम् सर्गस्थितिप्रलयकारणमादिदेवम् विश्वेश्वरं विजितविश्वमनोभिरामम् संसाररोगहरमौषधं द्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यम् वेदान्तवेदमदनद्यं पुरुषं महान्तम् नमामि भेदरहितं षड्भावशून्यम् संसाररोगहरमौषधं द्वितीयम्। प्रातः स्मरामि भवभीतिहरं सुरेशम् गङ्गाधरं वृषभवाहन अम्बिकेशम् खट्वाङ्गशूलवरदाभयहस्तमीशम् संसाररोगहरमौषधं द्वितीयम्। प्रातर्नमामि गिरीशं गिरिजार्धदेहम् सर्गस्थितिप्रलयकारणमादिदेवम् विश्वेश्वरं विजितविश्वमनोभिरामम् संसाररोगहरमौषधं द्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यम् वेदान्तवेदमदनद्यं पुरुषं महान्तम्। नमामि भेदरहितं षड्भावशून्यम्। संसाररोगहरमौषधं द्वितीयम्। प्रातः स्मरामि भवभीतिहरं सुरेशम्। गङ्गाधरं वृषभवाहन अम्बिकेशम्। खट्वाङ्गशूलवरदाभयहस्तमीशम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्नमामि गिरीशं गिरिजार्धदेहम्। सर्गस्थितिप्रलयकारणमादिदेवम्। विश्वेश्वरं विजितविश्वमनोभिरामम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यम्। वेदान्तवेदमदनद्यं पुरुषं महान्तम्। नमामि भेदरहितं षड्भावशून्यम्। संसाररोगहरमौषधं द्वितीयम्। प्रातः स्मरामि भवभीतिहरं सुरेशम्। गङ्गाधरं वृषभवाहन अम्बिकेशम्। खट्वाङ्गशूलवरदाभयहस्तमीशम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्नमामि गिरीशं गिरिजार्धदेहम्। सर्गस्थितिप्रलयकारणमादिदेवम्। विश्वेश्वरं विजितविश्वमनोभिरामम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यम्। वेदान्तवेदमदनद्यं पुरुषं महान्तम्। नमामि भेदरहितं षड्भावशून्यम्। संसाररोगहरमौषधं द्वितीयम्। प्रातः स्मरामि भवभीतिहरं सुरेशम्। गङ्गाधरं वृषभवाहन अम्बिकेशम्। खट्वाङ्गशूलवरदाभयहस्तमीशम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्नमामि गिरीशं गिरिजार्धदेहम्। सर्गस्थितिप्रलयकारणमादिदेवम्। विश्वेश्वरं विजितविश्वमनोभिरामम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यम्। वेदान्तवेदमदनद्यं पुरुषं महान्तम्। नमामि भेदरहितं षड्भावशून्यम्। संसाररोगहरमौषधं द्वितीयम्। प्रातः स्मरामि भवभीतिहरं सुरेशम्। गङ्गाधरं वृषभवाहन अम्बिकेशम्। खट्वाङ्गशूलवरदाभयहस्तमीशम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्नमामि गिरीशं गिरिजार्धदेहम्। सर्गस्थितिप्रलयकारणमादिदेवम्। विश्वेश्वरं विजितविश्वमनोभिरामम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यम्। वेदान्तवेदमदनद्यं पुरुषं महान्तम्। नमामि भेदरहितं षड्भावशून्यम्। संसाररोगहरमौषधं द्वितीयम्। प्रातः स्मरामि भवभीतिहरं सुरेशम्। गङ्गाधरं वृषभवाहन अम्बिकेशम्। खट्वाङ्गशूलवरदाभयहस्तमीशम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्नमामि गिरीशं गिरिजार्धदेहम्। सर्गस्थितिप्रलयकारणमादिदेवम्। विश्वेश्वरं विजितविश्वमनोभिरामम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यम्। वेदान्तवेदमदनद्यं पुरुषं महान्तम्। नमामि भेदरहितं षड्भावशून्यम्। संसाररोगहरमौषधं द्वितीयम्। प्रातः स्मरामि भवभीतिहरं सुरेशम्। गङ्गाधरं वृषभवाहन अम्बिकेशम्। खट्वाङ्गशूलवरदाभयहस्तमीशम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्नमामि गिरीशं गिरिजार्धदेहम्। सर्गस्थितिप्रलयकारणमादिदेवम्। विश्वेश्वरं विजितविश्वमनोभिरामम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यम्। वेदान्तवेदमदनद्यं पुरुषं महान्तम्। नमामि भेदरहितं षड्भावशून्यम्। संसाररोगहरमौषधं द्वितीयम्। प्रातः स्मरामि भवभीतिहरं सुरेशम्। गङ्गाधरं वृषभवाहन अम्बिकेशम्। खट्वाङ्गशूलवरदाभयहस्तमीशम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्नमामि गिरीशं गिरिजार्धदेहम्। सर्गस्थितिप्रलयकारणमादिदेवम्। विश्वेश्वरं विजितविश्वमनोभिरामम्। संसाररोगहरमौषधं द्वितीयम्। प्रातर्भजामि शिवमेकमनन्तमाद्यम्। वेदान्तवेदमदनद्यं पुरुषं महान्तम्। नमामि भेदरहितं षड्भावशून्यम्। संसाररोगहरमौषधं द्वितीयम्।